पूजयामि। ओम प्रवराय नमः। पूजयामि। ओम वरदाय नमः। पूजयामि। ओम वराय नमः। पूजयामि। ओम सर्वात्मने नमः। पूजयामि। ओम सर्वविख्याताय नमः। पूजयामि। ओम सर्वेस्मै नमः। पूजयामि। ओम सर्वकराय नमः। पूजयामि। ओम भवाय नमः। पूजयामि। ओम जटिने नमः। पूजयामि। ओम जन्मने नमः। पूजयामि। ओम शिखण्डिने नमः। ओम सर्वाङ्गाय नमः। ओम सर्वभावनाय नमः। ओम हराय नमः। ओम हरिणाक्षाय नमः। ओम सर्वभूतहराय नमः। ओम प्रभवे नमः। ओम प्रवृतये नमः। निवृत्तये नमः। ओम नियताय नमः। ओम शाश्वताय नमः। ओम ध्रुवाय नमः। ओम शमशानवासिने नमः। ओम भगवते नमः। ओम खचराय नमः। ओम गोचराय नमः। ओम अर्धनाय नमः। ओम अविद्यावाद्याय नमः। ओम महाकर्मणे नमः। ओम तपस्विने नमः। ओम भूतभावनाय नमः। ओम उन्मत्तवेदप्रपचन्नाय नमः। ओम सर्वलोकप्रजापते नमः। ओम महारूपाय नमः। ओम महाकायाय नमः। ओम मृतरूपाय नमः। पूजयामि। ओम महायशसे नमः। पूजयामि। ओम महात्मने नमः। पूजयामि। ओम सर्वभूतात्मने नमः। पूजयामि। ओम विश्वरूपाय नमः। पूजयामि। ओम महाहनवे नमः। पूजयामि। ओम लोकपालाय नमः। पूजयामि। ओम अन्तर्हितात्मने नमः। पूजयामि। ओम प्रसादाय नमः। पूजयामि। ओम हय गदर्भै नमः। पूजयामि। ओम पवित्राय नमः। ओम महते नमः। ओम नियमाय नमः। ओम नियमाश्रिताय नमः। ओम सर्वकर्मणे नमः। ओम स्वयंभूताय नमः। ओम आदये नमः। ओम आदिकाराय नमः। ओम निधये नमः। ओम सहस्राक्षाय नमः। ओम विशालाक्षाय नमः। ओम सोमाय नमः। ओम नक्षत्रसाधकाय नमः। ओम चन्द्राय नमः। ओम सूर्याय नमः। ओम शनैः नमः। ओम केतवे नमः। ओम ग्रहाय नमः। ओम ग्रहपतये नमः। ओम वराय नमः। ओम अत्रये नमः। ओम अत्र्यानमस्कृते नमः। ओम मृगबाणार्पणाय नमः। ओम अनघाय नमः। ओम महातपसे नमः। ओम घोरतपसे नमः। ओम अदीनाय नमः। ओम दीनसाधकाय नमः। ओम संवत्सराय नमः। ओम मन्त्राय नमः। ओम प्रमाणाय नमः। ओम परमतपसे नमः। ओम योगिने नमः। ओम योज्याय नमः। ओम महाबीजाय नमः। ओम महारेतसे नमः। ओम महाबलाय नमः। ओम सुवर्णरेतसे नमः। ओम सर्वज्ञाय नमः। ओम सुबीजाय नमः। ओम बीजवाहनाय नमः। ओम दशवाहवे नमः। ओम अनिमिषाय नमः। ओम नीलकण्ठाय नमः। ओम उमापतये नमः। ओम विश्वरूपाय नमः। ओम स्वयं श्रेष्ठाय नमः। ओम बलवीराय नमः। ओम अबलगणाय नमः। ओम गणकत्रे नमः। ओम गणपतये नमः। ओम दिग्वाससे नमः। ओम कामाय नमः। ओम मन्त्रविदे नमः। ओम परमन्त्राय नमः। ओम सर्वभावकराय नमः। ओम हराय नमः। ओम विभवे नमः। ओम महेश्वराय नमः। ओम नक्षन्तराय नमः। ओम महादेवाय नमः। ओम जगन्ने नमः। ओम धैत्यग्रे नमः। ओम कालाय नमः। ओम लोकधात्रे नमः। ओम गुणाकराय नमः। ओम सिंहशार्दूलरूपाय नमः। ओम कालयोगिने नमः। ओम महानादाय नमः। ओम सर्वकामाय नमः। ओम चतुष्पदाय नमः। ओम निशाचराय नमः। ओम प्रेतचारिणे नमः। ओम भूतचारिणे नमः। ओम महेश्वराय नमः। ओम बहुभूताय नमः। ओम बहुधराय नमः। ओम सर्वभावने नमः। ओम अमिताय नमः। ओम गदये नमः। ओम नृत्यप्रियाय नमः। ओम नृत्यनर्ताय नमः। ओम नर्तकाय नमः। ओम सर्वलालसाय नमः। ओम घोराय नमः। ओम महातपसै नमः। ओम पाशाय नमः। ओम नित्याय नमः। ओम गिरिरुहाय नमः। ओम नभसै नमः। ओम सहस्रहस्ताय नमः। ओम विजयाय नमः। ओम व्यवसायाय नमः। ओम अतीन्द्राय नमः। ओम अघर्षणाय नमः। ओम घर्षणात्मने नमः। ओम यज्ञे नमः। ओम कामनाशकाय नमः। ओम दक्षयागापहारिणे नमः। ओम सुसहाय नमः। ओम मध्यमाय नमः। ओम तेजोपहारिणे नमः। ओम बलग्रे नमः। ओम मुदिताय नमः। ओम अर्थाय नमः। ओम अजिताय नमः। ओम अवराय नमः। ओम गंभीरघोषाय नमः। ओम गंभीराय नमः। ओम गंभीरबलवाहनाय नमः। ओम न्यग्रोधरूपाय नमः। ओम विभवे नमः। ओम सुतीक्षदशाय नमः। ओम महाकायाय नमः। ओम महानाय नमः। ओम भिक्षुक्सेनाय नमः। ओम हरये नमः। ओम यज्ञाय नमः। ओम तीक्षतापाय नमः। ओम हर्यसाय नमः। ॐ सहायाय नमः। ॐ कर्मकालविदे नमः। ॐ विष्णुप्रदाय नमः। ॐ यज्ञाय नमः। ॐ समुद्राय नमः। ॐ वडवानमुखाय नमः। ॐ हुतासंसहाय नमः। ॐ प्रशान्तात्मने नमः। ॐ हुताशयाय नमः। ॐ उग्रतेजसे नमः। ॐ महातेजसे नमः। ॐ जन्याय नमः। ॐ विजयकालविदे नमः। ॐ ज्योतिषमनाय नमः। ॐ सिद्धये नमः। ॐ सर्वविग्रहाय नमः। ॐ शिखिने नमः। ॐ मुण्डिने नमः। ॐ जटिने नमः। ॐ ज्वालिने नमः। ॐ मूर्तिजाय नमः। ॐ मूर्धगाय नमः। ॐ वरिणे नमः। ॐ वेणविने नमः। ॐ पणविने नमः। ॐ तालिने नमः। ॐ खलिने नमः। ॐ कालकङ्कटाय नमः। ॐ नक्षत्रविग्रहमते नमः। ॐ गुणबद्धये नमः। ॐ ललाय नमः। ॐ अगमाय नमः। ॐ प्रजापतये नमः। ॐ विश्ववाहवे नमः। ॐ विभागाय नमः। ॐ सर्वगाय नमः। ॐ अमुखाय नमः। ॐ विमोचनाय नमः। ॐ सुरगणाय नमः। ॐ हिरण्यकवचोद्भवाय नमः। ॐ मृड्जाय नमः। ॐ वरचारणे नमः। ॐ महीचारणे नमः। ॐ श्रुताय नमः। ॐ सर्वसूर्यनिनादने नमः। ॐ सर्वतोवाद्यपरिग्रहाय नमः। ॐ व्यालरूपाय नमः। ॐ गुहावासने नमः। ॐ गुहाय नमः। ॐ मालिने नमः। ॐ तरङ्गविदे नमः। ॐ त्रिदशाय नमः। ॐ त्रिकालधृते नमः। ॐ सर्वबन्धिविमोचनाय नमः। ॐ असुन्द्रिणाय बन्धनाय नमः। ॐ साङ्ख्यप्रसादाय नमः। ॐ दुर्वाससे नमः। ॐ सर्वसाधनिमेषिताय नमः। ॐ प्रस्कन्दनाय नमः। ॐ विभाग्याय नमः। ॐ अतुल्याय नमः। ॐ यज्ञविभागविदे नमः। ॐ सर्ववासाय नमः। ॐ सर्वचारणे नमः। ॐ दुर्वाससे नमः। ॐ वासवाय नमः। ॐ अमराय नमः। ॐ हेमाय नमः। ॐ हेमकराय नमः। ॐ अज्ञेयाय नमः। ॐ सर्वधारणे नमः। ॐ धरोत्तमाय नमः। ॐ लोहिताक्षाय नमः। ॐ महाक्षाय नमः। ॐ विजयाक्षाय नमः। ॐ विशारदाय नमः। ॐ सङ्ग्रहाय नमः। ॐ निग्रहाय नमः। ॐ कर्त्रे नमः। ॐ सर्वचीरनिवासनाय नमः। ॐ मुख्याय नमः। ॐ अमुख्याय नमः। ॐ देहाय नमः। ॐ कारय नमः। ॐ सर्वकामदाय नमः। ॐ सर्वकालप्रसादाय नमः। ॐ सुबलाय नमः। ॐ बलरूपधृते नमः। ॐ सर्वकामवराय नमः। ॐ सर्वदाय नमः। ॐ सर्वतोमुखाय नमः। ॐ आकाशनिर्विरूपाय नमः। ॐ निपातिते नमः। ॐ अवसाय नमः। ॐ खगाय नमः। ॐ रौद्ररूपाय नमः। ॐ अंशवे नमः। ॐ आदित्याय नमः। ॐ बहुरश्मै नमः। ॐ सुभर्जिने नमः। ॐ वसुवेगाय नमः। ॐ महावेगाय नमः। ॐ मनोवेगाय नमः। ॐ निशाचराय नमः। ॐ सर्ववासिने नमः। ॐ श्रियावासिने नमः। ॐ उपदेशकराय नमः। ॐ अकाराय नमः। ॐ मुनये नमः। ॐ आत्मनिरालोकाय नमः। ॐ सम्भवाय नमः। ॐ सहस्रदाय नमः। ॐ पक्षिणे नमः। ॐ पक्षरूपाय नमः। ॐ अतिथिताय नमः। ॐ विश्वाम्पदे नमः। ॐ उन्मादाय नमः। ॐ मदनाय नमः। ॐ कामाय नमः। ॐ अश्वत्थाय नमः। ॐ अर्थकराय नमः। ॐ यशसे नमः। ॐ वामदेवाय नमः। ॐ वामनाय नमः। ॐ प्राच्यै नमः। ॐ दक्षिणाय नमः। ॐ वामनाय नमः। ॐ सिद्धयोगिने नमः। ॐ महर्षये नमः। ॐ सिद्धार्थाय नमः। ॐ सिद्धसाधकाय नमः। ॐ भिक्षवे नमः। ॐ भिक्षुरूपाय नमः। ॐ विपणाय नमः। ॐ मृदवे नमः। ॐ अव्ययाय नमः। ॐ महासेनाय नमः। ॐ विशाखाय नमः। ॐ षष्ठिभागाय नमः। ॐ गवाम्पते नमः। ॐ वज्रहस्ताय नमः। ॐ विस्कम्भिने नमः। ॐ चमुस्तम्भनाय नमः। ॐ वृतावृत्तिकाराय नमः। ॐ तालाय नमः। ॐ मधवे नमः। ॐ मधुकलोचनाय नमः। ॐ वासुपत्याय नमः। ॐ वाजसनाय नमः। ॐ नित्यमाश्रमपूजिताय नमः। ॐ ब्रह्मचारिणे नमः। ॐ लाकचारिणे नमः। ॐ सर्वचारिणे नमः। ॐ विचारविधे नमः। ॐ ईशानाय नमः ॐ ईश्वराय नमः ॐ कालाय नमः ॐ निशाचारणे नमः ॐ पिनाकपते नमः ॐ निमित्ताय नमः ॐ निमित्ताय नमः ॐ नन्दने नमः ॐ नन्दिकालाय नमः ॐ हरे नमः ॐ नन्दीश्वराय नमः ॐ नन्दिने नमः ॐ नन्दनाय नमः ॐ नन्दीवर्धनाय नमः ॐ भगहारणे नमः ॐ निहन्त्रे नमः ॐ कालाय नमः ॐ ब्रह्मणे नमः ॐ पितामहाय नमः ॐ चतुर्मुखाय नमः ॐ महालिङ्गाय नमः ॐ चारुलिङ्गाय नमः ॐ लिङ्गाध्यक्षाय नमः ॐ सुराध्यक्षाय नमः ॐ योगाध्यक्षाय नमः ॐ युगावाहनाय नमः ॐ बीजाध्यक्षाय नमः ॐ बीजकर्त्रे नमः ॐ आध्यात्मनुगताय नमः ॐ बलाय नमः ॐ इतिहासाय नमः ॐ सङ्कल्पाय नमः ॐ गौतमाय नमः ॐ निशाकराय नमः ॐ ददनाय नमः ॐ अदम्बाय नमः ॐ वेदम्बाय नमः ॐ वस्याय नमः ॐ वसकराय नमः ॐ कले नमः ॐ लोककर्त्रे नमः ॐ पशुपते नमः ॐ महाकर्त्रे नमः ॐ मौनसदाय नमः ॐ अक्षराय नमः ॐ परमाय ब्रह्मणे नमः ॐ बलवते नमः ॐ शक्राय नमः ॐ निते नमः ॐ अनिते नमः ॐ शुद्धात्मने नमः ॐ शुद्धाय नमः ॐ मान्याय नमः ॐ गतागताय नमः ॐ मूलप्रसादाय नमः ॐ सुस्वप्नाय नमः ॐ दर्पणाय नमः ॐ अमित्रजिते नमः ॐ वेदकराय नमः ॐ मन्त्रकाराय नमः ॐ विदुषे नमः ॐ समररुदनाय नमः ॐ महामेघनिवासने नमः ॐ महाघोराय नमः ॐ मनसने नमः ॐ कराय नमः ॐ अग्निज्वालाय नमः ॐ महाज्वालाय नमः ॐ अतिधूम्राय नमः ॐ भूताय नमः ॐ हविके नमः ॐ बिरसरणाय नमः ॐ सङ्गराय नमः ॐ नित्यं वर्चस्विने नमः ॐ धूमकेतनाय नमः ॐ नीलाय नमः ॐ मङ्गलुब्धाय नमः ॐ शोभनाय नमः ॐ निरवग्राय नमः ॐ स्वस्तिदाय नमः ॐ स्वस्तिभावाय नमः ॐ भागिन्ये नमः ॐ भागकराय नमः ॐ लङ्गवे नमः ॐ उत्कर्षङ्गाय नमः ॐ महाङ्गाय नमः ॐ महागर्भपरायणाय नमः ॐ कृष्णवर्णाय नमः ॐ सुवर्णाय नमः ॐ सर्वदेहिनामिन्द्राय नमः ॐ महापादाय नमः ॐ महास्ताय नमः ॐ महाकाय नमः ॐ महायसे नमः ॐ महामूर्धने नमः ॐ महामात्राय नमः ॐ महानेत्राय नमः ॐ विशालयाय नमः ॐ महाकर्महन्ताय नमः ॐ महाकरणाय नमः ॐ महोष्टाय नमः ॐ महाहनवे नमः ॐ महानासाय नमः ॐ महाकम्भवे नमः ॐ महाग्रीवाय नमः ॐ संसानभाजे नमः ॐ महावक्षसे नमः ॐ महोरस्काय नमः ॐ अन्तरात्मने नमः ॐ मृगालयाय नमः ॐ लम्बनाय नमः ॐ लम्बितोष्टाय नमः ॐ महामाये नमः ॐ पयोनिधे नमः ॐ महादन्ताय नमः ॐ महादिष्टाय नमः ॐ महाजिह्वाय नमः ॐ महामुखाय नमः ॐ महानखाय नमः ॐ महारोमणे नमः ॐ महाकोशाय नमः ॐ महाजटाय नमः ॐ प्रसन्नाय नमः ॐ प्रसादाय नमः ॐ प्रत्ययाय नमः ॐ गिरीशाय नमः ॐ स्नेहाय नमः ॐ अस्नेयाय नमः ॐ अजिताय नमः ॐ महामुने नमः ॐ वृक्षकराय नमः ॐ वृक्षकेतवे नमः ॐ अनलाय नमः ॐ वायुवाहनाय नमः ॐ गण्डनिलये नमः ॐ मेरुधाम्ने नमः ॐ देवाधिपतये नमः ॐ अथर्वशीर्षाय नमः ॐ समस्याय नमः ॐ दिग्सहस्रमितेक्षणाय नमः ॐ युजपादभुजाय नमः ॐ गुह्याय नमः ॐ प्रकाशाय नमः ॐ जङ्गमाय नमः ॐ अमोघार्थाय नमः ॐ प्रसादनाय नमः ॐ अविघ्नाय नमः ॐ सुदर्शनाय नमः ॐ ओंकाराय नमः ॐ प्रियाय नमः ॐ सर्वस्मै नमः ॐ कनकाय नमः ॐ काञ्चनचलवे नमः ॐ नवाभये नमः ॐ नन्दिकराय नमः ॐ भावाय नमः ॐ पुष्परस्पते नमः ॐ स्थिराय नमः ॐ द्वादशाय नमः ॐ त्रिसनाय नमः ॐ वदनाय नमः ॐ यज्ञाय नमः ॐ यज्ञसमाहिताय नमः ॐ भक्ताय नमः ॐ कवे नमः ॐ कालाय नमः ॐ नकराय नमः ॐ कालपूजिताय नमः ॐ सगणाय नमः ॐ गणकराय नमः ॐ भूतवाहनसारथये नमः ॐ भस्मशयाय नमः ॐ भस्मगोत्रे नमः ॐ भस्मभूताय नमः ॐ करे नमः ॐ गणाय नमः ॐ लोकपालाय नमः ॐ अलोकाय नमः ॐ महात्मने नमः ॐ सर्वपूजिताय नमः ॐ सुखाय नमः ॐ त्रिशूलाय नमः ॐ सम्पन्नाय नमः ॐ शुचे नमः ॐ भूतनिसेविताय नमः ॐ आश्रमस्थाय नमः ॐ क्रियावस्थाय नमः ॐ विश्वकर्मपते नमः ॐ वराय नमः ॐ विशालशाखाय नमः ॐ ताम्रोष्टिने नमः ॐ अम्बुजलाय नमः ॐ सुनिश्चिताय नमः ॐ कपिलाय नमः ॐ कपिसाय नमः ॐ शुक्लाय नमः ॐ आयुषे नमः ॐ परस्मै नमः ॐ अपरस्मै नमः ॐ गन्धर्वाय नमः ॐ अदिते नमः ॐ ताक्षर्याय नमः ॐ सुविज्ञेयाय नमः। ॐ सुशारदाय नमः। ॐ परच्छायुधाय नमः। ॐ देवाय नमः। ॐ अनुकारणे नमः। ॐ सुभद्राय नमः। ॐ तूष्णी ॐ तुम्बवीराय नमः। ॐ महाक्रोधाय नमः। ॐ ऊर्ध्वरेतसे नमः। ॐ जलसाय नमः। ॐ उग्राय नमः। ॐ वंशकराय नमः। ॐ वंशाय नमः। ॐ वंशनादाय नमः। ॐ अनिदिताय नमः। ॐ सर्वाङ्गरूपाय नमः। ॐ महाविनये नमः। ॐ सूर्योदयाय नमः। ॐ नीलयाय नमः। ॐ अनलाय नमः। ॐ वन्दनाय नमः। ॐ बन्धकर्त्रे नमः। ॐ सुबन्धविमोचनाय नमः। ॐ सयज्ञानये नमः। ॐ सकामारे नमः। ॐ महादुष्टाय नमः। ॐ महायुधाय नमः। ॐ बहुधानिन्दिताय नमः। ॐ सर्वाय नमः। ॐ शङ्कराय नमः। ॐ शङ्कराय नमः। ॐ अगणाय नमः। ॐ अमेरसाय नमः। ॐ महादेवाय नमः। ॐ विश्वदेवाय नमः। ॐ सुरारिघ्ने नमः। ॐ बर्हिबुघ्नाय नमः। ॐ अनिलाभाय नमः। ॐ चकितानाय नमः। ॐ हविके नमः। ॐ अजेपदे नमः। ॐ कपालिने नमः। ॐ त्रिशङ्कवे नमः। ॐ अजिताय नमः। ॐ शिवाय नमः। ॐ धन्वन्तरे नमः। ॐ धूमकेतवे नमः। ॐ स्कन्धाय नमः। ॐ वैश्रवणाय नमः। ॐ धात्रे नमः। ॐ शक्राय नमः। ॐ विष्णवे नमः। ॐ मित्राय नमः। ॐ तुष्ट्रे नमः। ॐ धूम्राय नमः। ॐ धराय नमः। ॐ प्रभुराय नमः। ॐ सर्वगाय वाहवे नमः। ॐ अर्यमणे नमः। ॐ सवित्रे नमः। ॐ रवे नमः। ॐ उपसङ्गवे नमः। ॐ विधात्रे नमः। ॐ मान्दात्रे नमः। ॐ भूतभावनाय नमः। ॐ विभवे नमः। ॐ वर्णविभावने नमः। ॐ सर्वकामयुगाभानाय नमः। ॐ पद्मनाभाय नमः। ॐ महागर्भाय नमः। ॐ चन्द्रवक्त्राय नमः। ॐ अनिलाय नमः। ॐ अनलाय नमः। ॐ बलपते नमः। ॐ उपशान्ते नमः। ॐ पुराणाय नमः। ॐ पुण्यचक्रुणे नमः। ॐ कुरुकर्त्रे नमः। ॐ कुरुवाहिने नमः। ॐ कुरुभूताय नमः। ॐ गुणोषधाय नमः। ॐ सर्वाशयाय नमः। ॐ गर्भचारिणे नमः। ॐ सर्वेषां प्राणिनां पते नमः। ॐ देवदेवाय नमः। ॐ सुखशक्ताय नमः। ॐ सते नमः। ॐ असते नमः। ॐ सर्वरत्नविदे नमः। ॐ कैलासगिरिवासने नमः। ॐ हिमद्गिरिसंश्रयाय नमः। ॐ कुलहारणे नमः। ॐ कुलकर्त्रे नमः। ॐ बहुविद्याय नमः। ॐ बहुप्रदाय नमः। ॐ वाणिजाय नमः। ॐ वर्धकिने नमः। ॐ वृक्षाय नमः। ॐ बकुलाय नमः। ॐ चन्दनाय नमः। ॐ चन्दाय नमः। ॐ सारग्रीवाय नमः। ॐ महाजिगोत्रे नमः। ॐ अलोलाय नमः। ॐ महोषधाय नमः। ॐ सिद्धार्थकारणे नमः। ॐ सिद्धार्थाय नमः। ॐ छन्दो व्याकरणोत्तरणाय नमः। ॐ सिंहनादाय नमः। ॐ सिंहदृष्टाय नमः। ॐ सिंहगाय नमः। ॐ सिंहवाहनाय नमः। ॐ प्रभवात्मने नमः। ॐ जगत्कालस्तनाय नमः। ॐ लोकहिताय नमः। ॐ तरे नमः। ॐ सारङ्गाय नमः। ॐ नवचक्रांगाय नमः। ॐ केतुमालिन्ये नमः। ॐ सभावनाय नमः। ॐ भूतानलाय नमः। ॐ भूतपते नमः। ॐ अहोरात्राय नमः। ॐ अनन्दिताय नमः। ॐ सर्वभूतानां वजित्रे नमः। ॐ सर्वभूतानिलये नमः। ॐ विभवे नमः। ॐ भवाय नमः। ॐ अमोघाय नमः। ॐ संयताय नमः। ॐ अश्वाय नमः। ॐ भोजनाय नमः। ॐ प्राणधारणाय नमः। ॐ धृतिमते नमः। ॐ मतिमते नमः। ॐ दक्षाय नमः। ॐ सतिकृताय नमः। ॐ युगान्धिपाय नमः। ॐ गोपालाय नमः। ॐ गोपते नमः। ॐ ग्रामाय नमः। ॐ गोवर्चवसाय नमः। ॐ हरे नमः। ॐ हिरण्यवाहवे नमः। ॐ प्रवेशिनागोपालाय नमः। ॐ प्रतिष्ठिताय नमः। ॐ महाहर्षाय नमः। ॐ जितकामाय नमः। ॐ जितेन्द्रियाय नमः। ॐ गन्धाराय नमः। ॐ सुवासाय नमः। ॐ तपसक्तये नमः। ॐ रतये नमः। ॐ नराय नमः। ॐ महागीताय नमः। ॐ महानृत्याय नमः। ॐ अप्सरोगणसेविताय नमः। ॐ महाकेतवे नमः। ॐ महाधातवे नमः। ॐ मेघसानुचाराय नमः। ॐ चलाय नमः। ॐ आवेदनीयाय नमः। ॐ आदेशाय नमः। ॐ सर्वगन्धसुखाय नमः। ॐ तोरणाय नमः। ॐ तारणाय नमः। ॐ वाताय नमः। ॐ परब्रह्मे नमः। ॐ पतिकेसराय नमः। ॐ संयोगवर्धनाय नमः। ॐ वृद्धाय नमः। ॐ अतिवृद्धाय नमः। ॐ गुणाधिकाय नमः। ॐ नित्यात्मसहाय नमः। ॐ देवासुरपते नमः। ॐ पत्न्यै नमः। ॐ युगाय नमः। ॐ युगभावे नमः। ॐ महारथाय नमः ॐ रघुकुलाय नमः ॐ जीवनाय नमः ॐ मन्दाय नमः ॐ भाष्याय नमः ॐ रजसाय नमः ॐ रत्नप्रभूताय नमः ॐ रत्नाङ्गाय नमः ॐ महारणवनिवेशिताविधे नमः ॐ मूलाय नमः ॐ शूलाय नमः ॐ मीताय नमः ॐ सीतायुक्ताय नमः ॐ लोहिते नमः ॐ आरोहणाय नमः ॐ अधिलोहाय नमः ॐ क्षीरधारणे नमः ॐ महायसे नमः ॐ सेनाकल्पाय नमः ॐ महाकल्पाय नमः ॐ रुद्राय नमः ॐ शङ्कराय नमः ॐ हरे नमः ॐ रूपाय नमः ॐ महारूपाय नमः ॐ महानागयाय नमः ॐ अवधाय नमः ॐ न्यायनिर्वाणाय नमः ॐ पादाय नमः ॐ पठिताय नमः ॐ अचलोपाय नमः ॐ बहुमालाय नमः ॐ महामालाय नमः ॐ ससिने हरसुलोचनाय नमः ॐ विस्तराय लवण्याय कृपूपाय नमः ॐ त्रियुगाय नमः ॐ सफलोदयाय नमः ॐ त्रिलोचनाय नमः ॐ विसन्नाय नमः ॐ मणिविध्वाय नमः ॐ जटाधराय नमः ॐ बिन्दवे नमः ॐ विसर्गाय नमः ॐ सुमुखाय नमः ॐ सराय नमः ॐ सर्वायुधाय नमः ॐ सहाय नमः ॐ निवेदनाय नमः ॐ सुखजाताय नमः ॐ सुगन्धराय नमः ॐ महाधनुषे नमः ॐ भगवते ग्रन्थपालिने नमः ॐ सर्वकर्मानुत्थनाय नमः ॐ मन्थनाय बहुलाय वायवे नमः ॐ सकलाय नमः ॐ सर्वलोचनाय नमः ॐ तलस्थलाय नमः ॐ करस्थालिने नमः ॐ ऊर्ध्वसंघनाय नमः ॐ महते नमः ॐ छत्राय नमः ॐ सुचित्राय नमः ॐ विख्यातलोकाय नमः ॐ सर्वाश्रियाय क्रमाय नमः ॐ मुण्डाय नमः ॐ विरूपाय नमः ॐ विकृताय नमः ॐ दण्डने नमः ॐ कुण्डिने नमः ॐ विकुरणाय नमः ॐ हर्यक्षाय नमः ॐ कुकुभाय नमः ॐ वज्रिणे नमः ॐ सतजिह्वाय नमः ॐ सहस्रपादे सहस्रमूर्धने नमः ॐ देवेन्द्राय नमः ॐ सर्वदेवमयाय नमः ॐ गुरुवे नमः ॐ सहस्रबाहवे नमः ॐ सर्वाङ्गाय नमः ॐ शरण्डाय नमः ॐ सर्वलोककृते नमः ॐ पवित्राय नमः ॐ त्रिकुटमन्त्राय नमः ॐ कनिष्ठाय नमः ॐ कृष्णपिङ्गलाय नमः ॐ ब्रह्मदण्डविनिम्रमात्रे नमः ॐ शतग्निपातशक्तिमते नमः ॐ पद्मगर्भाय नमः ॐ महागर्भाय नमः ॐ ब्रह्मगर्भाय नमः ॐ जलोद्भवाय नमः ॐ गवस्तये नमः ॐ ब्रह्मकृते नमः ॐ ब्रह्मणे नमः ॐ ब्रह्मविदे नमः ॐ ब्रह्मणाय नमः ॐ गतये नमः ॐ अनन्तरूपाय नमः ॐ नेकात्मने नमः ॐ स्वयंभुवाय तेज ॐ स्वयंभुवाय तिगमत जैसे नमः ॐ ऊर्ध्वगात्मने नमः ॐ पशुपते नमः ॐ वातरंगसे नमः ॐ मनोजवाय नमः ॐ नन्दने नमः ॐ पद्मनालग्राय नमः ॐ सुन्दराय नमः ॐ धराय नमः ॐ कर्णिकार महास्रवे नमः ॐ नीलमौल्ये नमः ॐ पिनाकधृते नमः ॐ उमापते नमः ॐ उमान्धकाय नमः ॐ जान्यधृते नमः ॐ उमाधयाय नमः ॐ वराय वराहाय नमः ॐ वरदाय नमः ॐ वरुण्ये नमः ॐ सुमासनाय नमः ॐ महाप्रसादाय नमः ॐ रमणाय नमः ॐ शत्रुघ्ने नमः ॐ श्वेतपिङ्गलाय नमः ॐ पीतात्मने नमः ॐ परमात्मने नमः ॐ प्रयतात्मने नमः ॐ प्रधानधृते नमः ॐ सर्वपार्श्वमुखाय नमः ॐ त्र्यक्षाय नमः ॐ धर्मसाधारणाय वराय नमः ॐ चराचरात्मने नमः ॐ सूक्ष्मात्मने नमः ॐ अमृताय गोपुरश्चराय नमः ॐ सार्धस्यै नमः ॐ आदित्याय वसे नमः ॐ विभस्ते सवितामृताय नमः ॐ विवसाय नमः ॐ सुसञ्चेपाय विस्तराय स्वर्गाय नमः ॐ पर्याय नराय नमः ॐ ऋतये नमः ॐ संवत्सराय नमः ॐ मासाय नमः ॐ पक्षाय नमः ॐ साङ्ख्यसमापनाय नमः ॐ कालेभ्यो नमः ॐ काष्ठेभ्यो नमः ॐ लवेभ्यो नमः ॐ मातृभ्यो नमः ॐ मुहूर्ताच्यपच्छाभ्यो नमः ॐ क्षणेभ्यो नमः ॐ विश्वक्षेत्राय नमः ॐ प्रजाबीजाय नमः ॐ लिंगाय नमः ॐ पद्मनिर्गमाय नमः ॐ सते नमः ॐ असते नमः ॐ व्यक्ताय नमः ॐ अव्यक्ताय नमः ॐ पित्रे नमः ॐ मात्रे नमः ॐ पितामहाय नमः ॐ स्वर्गद्वाराय नमः ॐ प्रजाद्वाराय नमः ॐ मोक्षद्वाराय नमः ॐ त्रिविष्टपाय नमः ॐ निर्वाणाय नमः ॐ हृदानाय नमः ॐ ब्रह्मलोकाय नमः ॐ परस्मगते नमः ॐ देवासुरविनिमात्रे नमः ॐ देवासुरपरायणाय नमः ॐ देवासुरगुरुवे नमः ॐ देवाय नमः ॐ सुरासुरनमस्कृत्याय नमः। ॐ देवासुरमहामाताय नमः। ॐ देवासुरगणाध्याय नमः। ॐ देवासुरगणाध्यक्षाय नमः। ॐ देवासुरगणागृह्णे नमः। ॐ देवादिदेवाय नमः। ॐ देवर्षे नमः। ॐ देवासुरवरप्रदाय नमः। ॐ देवासुरश्राय नमः। ॐ विश्वासमय नमः। ॐ देवासुरमहेश्वराय नमः। ॐ सर्वदेवमयाय नमः। ॐ अचिन्त्याय नमः। ॐ देवात्मने नमः। ॐ आत्मसम्भवाय नमः। ॐ उद्दिदे नमः। ॐ त्रिविक्रमाय नमः। ॐ वेदाय नमः। ॐ वृजसे नमः। ॐ निरजसे नमः। ॐ अमराय नमः। ॐ ईडानाय नमः। ॐ हस्तीश्वराय नमः। ॐ व्याघ्राय नमः। ॐ देवसंज्ञाय नमः। ॐ नरसभाय नमः। ॐ विबुधाय नमः। ॐ अग्निवराय नमः। ॐ सूक्ष्माय नमः। ॐ सर्वदेवाय नमः। ॐ तपोवनाय नमः। ॐ संयुक्ताय नमः। ॐ शोभनाय नमः। ॐ वज्रणे नमः। ॐ प्रसानां प्रभवाय नमः। ॐ अव्ययाय नमः। ॐ गुह्याय नमः। ॐ कान्ताय नमः। ॐ निजाय सर्गाय नमः। ॐ पवित्राय नमः। ॐ सर्वपावनाय नमः। ॐ सिंहृणे नमः। ॐ सिंहप्रियाय नमः। ॐ प्रभवे नमः। ॐ राजराजाय नमः। ॐ निरामयाय नमः। ॐ अभिरामाय नमः। ॐ सुरगणाय नमः। ॐ विरामाय नमः। ॐ सर्वसाधनाय नमः। ॐ ललाटाक्षाय नमः। ॐ विश्वदेवाय नमः। ॐ हरिणाय नमः। ॐ ब्रह्मवर्चसे नमः। ॐ स्थावरणां पते नमः। ॐ लीलेन्द्रियवर्धनाय नमः। ॐ सिद्धार्थाय नमः। ॐ सिद्धभूतार्थाय नमः। ॐ अचिन्ताय नमः। ॐ सत्यव्रताय नमः। ॐ शुचे नमः। ॐ व्रताधिपाय नमः। ॐ परस्मै नमः। ॐ ब्रह्मणे नमः। ॐ भक्तानां परमायै गते नमः। ॐ विमुक्ताय नमः। ॐ मुक्ततेजसे नमः। ॐ श्रीमते नमः। ॐ श्रीवर्धनाय नमः। ॐ जगते नमः। ॐ विश्वेश्वराय नमः। ॐ घुष्मेश्वराय नमः। ॐ सोमनाथाय नमः। ॐ केदारनाथाय नमः। ॐ ऋषीश्वराय नमः। ॐ त्र्यम्बकेश्वराय नमः। ॐ कृष्णेश्वराय नमः। ॐ सोमनाथाय नमः। ॐ मल्लिकेश्वराय नमः। ॐ ललितेश्वराय नमः। सम्पूजयामि। हाँ। जय।